सर्वकार्यविजयमुलकु सर्वमङ्गलमुलकु श्रीविनायक अष्टोत्तरशतनामावली शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कम् गजाननमहन्निशम् अनेकदन्तं भक्तानां एकदन्तमुपस्महे ॐ श्रीविनायकाष्टोत्तरशतनामावली ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः ॐ स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ अध्यक्षाय नमः ॐ विजयप्रियाय नमः ॐ अग्निगर्भच्छिदे नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीप्रदाय नमः ॐ अव्ययाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वतनयाय नमः ॐ सर्वरीप्रियाय नमः ॐ सर्वात्मकाय नमः वं सृष्टिकर्त्रे देवाय नमः ॐ अनेकाचित्ताय शिवाय नमः ॐ शुद्धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ं गजाननाय नमः वों दोयिमात्रेयाय नमः वों मुनिस्तुच्याय नमः वं भक्तविघ्नविनाशनाय नमः वों एकदन्ताय नमः वो चतुर्बाहवे नमः वों शक्तिसंयुताय नमः ॐ लम्बोदराय नमः ॐ शूर्पकर्णाय नमः ॐ हरये नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ कालाय नमः ॐ ग्रहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ओं स्वयंसिद्धाय नमः ॐ सिद्धाचितपदाम्बुजा बीजपूरफलासक्ताय नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने नमः ॐ द्विजप्रियाय नमः ॐ वीतभयाय नमः ॐ गदिने नमः ॐ चक्रिने नमः ॐ इक्षुचापद्रुते नमः ॐ श्रीदाय नमः म् अजाय नमः वं उत्पलकराय नमः वों श्रीपतये नमः वों स्तुतिहर्षिताय नमः वों कुलाद्रिभेत्रे जटिलाय नमः वं कलिकल्मषनाशनाय नमः वों चन्द्रचूडामनये नमः वों कान्ताय नमः ॐ पापहारिणे नमः ॐ समाहिताय नमः ॐ आश्रिताय नमः ॐ श्रीकराय नमः ॐ सौम्याय नमः ॐ भक्तवाञ्चितदायकाय नमः ॐ शान्ताय नमः ॐ कैवल्यसुखदाय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ ज्ञानिने नमः ॐ दयायुताय नमः ॐ दान्ताय ब्रह्मद्वेषविवर्जिताय नमः ॐ प्रमत्तदैच्यभयदाय नमः ॐ श्रीकण्ठाय नमः ॐ विबुधेश्वराय नमः ॐ रमाचिताय नमः ॐ निदये नमः ॐ नागराजयज्ञोपवीतये नमः ॐ स्थूलकण्ठाय नमः ॐ स्वयङ्कर्त्रे नमः ॐ श्यामगोपप्रियाय नमः ॐ परस्मै स्थूलतुण्डाय नमः अग्रण्यै धीराय नमः वं वागीशाय नमः वों सिद्धिदायकाय नमः वों दुर्वाभिल्वप्रियाय नमः वं अव्यक्तमूर्तये नमः वों अद्भुतमूर्तिमते नमः वों शैलेन्द्रतनुजोद्गकेलनोत्सुखमानसाय नमः वों मन्मदविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ मायिने नमः वों मूषिकवाहनाय नमः ॐ हृष्टाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मने नमः वों सर्वसिद्धिप्रदायकाय नमः